अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चदश सर्गः। सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवेक्षमाणश्च महीं सर्वां तामनववैक्षत सन्तानकलताभिश्च पादपैरुपशोभिताम् दिव्यगन्धरसोपेताम् सर्वतः समलङ्कृताम् तां सनन्दनसङ्काशाम् मृगपक्षिभिरावृताम् हार्म्यप्रासादसम्बन्धाम् कोकिलाकुलनिस्वनाम् काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभिताम् बह्वासनकुतोपेताम् बहुभूमिगृहायुताम् सर्वर्तुकुसुमैरम्याम् फलवद्भिश्च पादपैः पुष्पितानमशोकानाम् श्रिया सूर्योदयप्रभाम् प्रदीप्तामिव तत्रस्थो मारुतिः सुमुधैक्षत निष्पत्रशाकाम् विहगैः क्रियमाणामिवासकृत् विनिष्पतद्भिश्यतश्चित्रैः पुष्पावतंसकैः आमूलपुष्पनिचितैः अशोकैः शोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीम् कर्णिकारैः कुसुमितैः किंसुकैश्च सुपुष्पितैः सदेशप्रभया तेषाम् प्रदीप्त इव सर्वतः पुन्नागः सप्तवर्णाश्च चम्पकोद्दालकास्तथा विवृद्धमूला बहुवा शोभन्ते स्म सुपुष्पिताः शान्तकुम्भनिवा केचिदिग्निशकोपमाः नीलाञ्जननिभा केचित् तत्राशोकाः सहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतम् द्वितीयमिव चाकाशं पुष्पज्योतिर्गणायुतं पुष्परत्नशतैश्चित्रं पञ्चमं सागरं यथा सर्वत्र पुष्पैर्निचितं पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवाहं पुण्यगन्धं मनोरमम् शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवनिकायं तु तस्यां वानरपुङ्गवः सददर्शाभिदूरस्थं चैत्यपासादमुच्छ्रितं मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरं प्रवालकृतसोपानं तप्तकाञ्चनवेदिकम् मुष्णन्तमिव चक्षुषी द्योतमानामिव श्रिया विमलं प्रांशुभावत्वात् उल्लिखन्तमिवाम्बरम् ततो मलिनसंवीतां राक्षसीभिः समावृताम् उपवासकृशां दीनां निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलाम् मन्दं प्रख्यायमानेन रूपेण रुचिरप्रभाम् पिनद्धां धूमजालेन सिकामिव विभावसोः पीतेनैकेन संवितां क्लिष्टोनोत्तमवाससा सपं कामनलङ्कारां विपद्मामिव पद्मिनीं व्रीडितां दुःखसन्तप्तां परिम्लानां तपस्विनीं ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् अश्रुपूर्णमुखीं दीनां कृशामनसनेन च शोकध्यानपरां दीनां नित्यं दुःखपरायणां प्रियं पश्यन्तीं राक्षसीगणं स्वगणेन मृगीं हीनां
स्वगुणाभिवृतामिव नीलनागाभयाव्येण्या जगनं गतयैकया नीलया नीरदापाये वनराज्यामहीमिव सुकर्हां दुःखसन्तप्तां व्यसनानमकोविधां तां समीक्ष विशालाक्षिम् अधिकं मलिनां कृशां तर्कयामास सीतेति कारणैरुपपादिभिः ह्रियमाणा तदा तेन रक्षसा कामरूपिणी यथा रूपा हि दृष्टा वै तथा रूपेयमङ्गना पूर्णचन्द्राननां शुभ्रूं चारुवृत्तपयोधरां कुर्वन्तीं प्रभया देवीं सर्वावितिमिरादिशः तां नीलकेशिं बिम्बोष्टिं सुमज्जां सुप्रतिष्ठितां सीतां पद्मपलासाक्षिं मन्मथस्य रथिं यथा इष्टां सर्वस्य जगतः पूर्णचन्द्रप्रभामिव भूमौ सुतनुमासीनां नियतामिव तापसीं निःश्वासबहुलूं भीरुं भुजगदेन्द्रवधूमिव शोकजालेन महता विततेन न राजतीं संसक्तां धूमजालेन सिकामिव विभावसो तां स्मृतिमिव संदिग्धां बुद्धिं निपतितामिव विहतामिव च श्राद्धम् आशां प्रतिहतामिव सोपसर्गां यथा सिद्धिं बुद्धिं सकलुषामिव अभूतेनापवादेन कीर्तिं निपतितामिव रामोपरोधव्यदितां रक्षो हरणकर्षिताम् अबलां मृगशाभाक्षिं वीक्षमाणां ततस्ततः बाष्पाम्बुपरिपूर्णेन कृष्णवक्राक्षिपक्ष्मणा वदनेन प्रसन्नेन निःश्वसन्तीं पुनः पुनः मलपङ्कधारं दीनां मण्डनार्हममुण्डितां प्रभां नक्षत्रराजस्य कालमेघैरिवावृतां तस्य सन्दिदिहे बुद्धिर्महुः सीतां निरीक्ष्यतु आम्नाया नाम योगेन विद्यां प्रसितिलामिव दुःखेन बुबुधे सीतां हनुमाननलङ्कृतां संस्कारेण यथा हीनां वाचमार्थान्तरं गतां तां समीक्ष विशालाक्षिं राजपुत्रीमनिन्दितां तर्कयामास सीतेति कारणैरुपपादिभिः वैदेह्यायानि चाङ्गेषु तदा रामोऽन्वकीर्तयत् तान्याभरणजालानि शाकाशोभिन्यलक्षयत् सुकृतौ कर्णवेष्टौ च स्वदंष्ट्रौ च सुसंस्थितौ मणिविद्रुमचित्राणि हस्तेष्वाभरणानि च श्यामानि चिरायुक्त्वत् तदा संस्थानवन्ति च तान्यैवेतानि मान्येऽहं यानि रामोऽन्वकीर्तयत् तत्र यान्यावहीनानि तान्याहं नोपलक्षये यान्यस्यानावहीनानि तानीमानि न संशयः पीतं कनकपट्टाभं स्त्रस्तं तद्वसनं शुभम् उत्तरीयं नगासक्तं तदा दृष्टं प्लवङ्गमैः भूषणानि च मुख्यानि दृष्टानि धरणीतले अनैयावापविद्धानि स्वनवन्ति महान्ति च इदं चिरगृहीता त्वात् वसनं क्लिष्टवत्तरं तदापि नूनं तद्वर्णं तदा श्रीमज्जतेतरत् इयं कनकवर्णाङ्गी रामस्य महिषी प्रिया प्रणष्टापि सीतायास्य मनसो न प्रणश्यति इयं सा यत्कृते रामा चतुर्भिः परितप्यते कारुण्येन नृशंस्येन शोकेन मदनेन च
स्त्री प्रणष्टेति कारुण्यात् आश्रितेत्यानुशंस्यतः पत्नी नष्टेति शोकेन प्रियेति मदनेन च अस्या देव्या यथा रूपम् अङ्गप्रत्यङ्गसौष्ठवम् रामस्य च यथा रूपम् तस्येयमसि ते क्षणा अस्या देव्या मनस्तस्मिन् तस्य चास्यं प्रतिष्ठितम् तेनेयं स च धर्मात्मा मुहूर्तमपि जीवति दुष्करं कृतवान् रामाहीनो यदनया प्रभुः धारयत्यात्मनो देहं न शोकेनावसीदति दुष्करं कुरुते रामाय इमां मत्तकाशिनीं सीतां विना महाबाहुर्मुहूर्तमपि जीवति एवं सीतां तदा दृष्ट्वा हृष्टः पवनसम्भवः जगाम मनसा रामं प्रशंस च तं प्रभुम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चदश सर्गः। अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षोडश सर्गः। प्रशस्यतु प्रशस्ताव्यं सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरोऽभवत् समुहूर्तमिव ज्ञात्वा बाष्पपर्याकुलेक्षणः सीतामश्रित्य तेजस्वी हनुमान् विललापः मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यर्थं क्षुभ्यते देवी गङ्गेव जलदागमे तुल्यशीलवयोवृत्तां तुल्याभिजनलक्षणां राघवोर्हति वैदेहीं तं चेयमसि ते क्षणा तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत् अस्या हेतोर्विशालाक्षा हतो वाली महाबलः रावणप्रतिमो वीर्ये कम्भं दच्च निपातितः विरादच्च हता संख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः 14,000 रक्षसां भीमकर्मणां निहतानि जनस्ताने शरैरग्निशिकोपमैः करच्च निहतः संख्ये त्रिशिराच्च निपातितः दूषणच्च महातेजा रामेण विदितात्मना ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीव प्राप्तवान् लोकसत्कृतम् सागरच्च मया क्रान्ता श्रीमान् नदनदीपतिः अस्या हेतोर्विशालाक्षा पुरी चेयं निरीक्षिता यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्या कृते जगच्चापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् इयं सा धर्मशीलस्य मैथिलस्य महात्मनः सुता जनकराजस्य सीता भर्तृदृढव्रता उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुकक्षते पद्मरेणुनिभैकीर्णा शुभैकेदारपांशुभिः विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः
स्नुषादशरथस्येषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतघ्नस्य रामस्य विदितात्मनः इयं साधयिता भार्या राक्षसी वशमागता सर्वान् भोगान् परित्यज्य भर्तुस्नेहबलात्कृता अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनं सन्तुष्टा फलमूलेन भर्तुशुश्रूषेणे रथा या परां भजते प्रीतिं वनेऽपि भवने यथा सेयं कनकवर्णाङ्गी नित्यं सुस्मितभाषिणी सहते यातनामेताम् अनर्थानामभागिनी इयां तु शीलसम्पन्नां द्रष्टुमर्हति राघवः रावणेन प्रमितितां प्रापामिव पिपासितः अस्या नूनं पुनर्लाभात् राघव प्रीतिमेष्यति राजा राज्यपरिभ्रष्टः पुनः प्राप्येव मेधिनीं कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयत्यात्मनो देहं तत्समागमकाङ्क्षानि नैषा पश्यति राक्षस्या नेमान् पुष्पफलद्रुमान् एकस्तहृदया नूनं राममेवानुपश्यति भर्ता नाम परं नार्या भूषणं भूषणादपि एषा तु रहिता तेन भूषणर्हा न शोभते दुष्करं कुरुते रामो हीनो यदनया प्रभुः धारयत्यात्मनो देहं न दुःखेनावसीदति इमामसितकेशान्तां शतपत्रनिवेक्षणां सुखार्हां दुःखितां दृष्ट्वा ममापि व्यथितं मनः क्षितिक्षमा पुष्करसन्निभाक्षी या रक्षिता राघवलक्ष्मणभ्यां सा राक्षसीभिर्विकृते क्षणाभिः संरक्ष्यते सम्प्रति वृक्षमूले हिमहत नलिनी वा नष्टशोभा व्यसनपरम्परया निपीड्यमाना सहचररहिते वा चक्रवाकी जनकसुता कृपाणां दशां प्रपन्ना अस्या हि पुष्पावनताग्रशाखा शोकं दृढं वै जनयन्त्य शोकाः हिमव्यपायेन च मन्दरश्मिरभ्युत्थितो नैकसहस्ररश्मिः इत्येवमर्धं कपिरन्ववेक्ष सीतेयमित्येव निविष्टबुद्धिः संसृत्य तस्मिन्निशसादवृक्षे बलिहरिणा वृषभस्तरस्वी इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षोडश सर्गः अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तदश सर्गः ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं प्रजगामनवश्चन्द्रो हंसो नीलमिवोदकम् साचिव्यमिव कुर्वन् सत्प्रभया निर्मलप्रभः चन्द्रमा रश्मिभिश्चैतैः शिशेवे पवनात्मजम् स ददर्श ततः सीतां पूर्णचन्द्रनिभाननाम् शोकभारैरिव न्यस्तां भारैर्नावमिवाम्भसि दिदृक्षमाणो वैदेहीं हनुमान् मारुतात्मजः स ददर्शा विदूरस्था राक्षसीर्घोरदर्शनाः एकाक्षीमेककर्णाञ्च कर्णप्रावराणां तथा अकर्णां शङ्कुकर्णाञ्च मस्तकोच्चावसनानिकम् अतिकायोत्तमाङ्गीं च तनुदीर्घशिरोधरां ध्वस्तकेशिं तथा केशिं केशकम्बलधारिणीं लम्बकर्णललाटां च लम्बोदरपयोधरां
లంబోష్టిం చుబుకోష్టిం చ లంబాస్యాం లంబజానుకాం హ్రస్వదీర్ఘాం తదా కుబ్జాం వికటాం వామనాం తదా कराळं भग्नवक्त्रां च पिङ्गाक्षिं विकृताननां विकृता पिङ्गळा काळी क्रोधना कलहप्रियाः कालायस महाशूलकूटमुद्गरधारिणीः वराह मृगशार्दूला महिषाजशिवामुखीः गजोष्ट्रहयपाधीश्च निकातशिरसोपरा एकहस्तैकपादाश्च करकर्ण्यस्वकर्णिकाः गोकर्णीर्हस्तकर्णाश्च हरिकर्णीस्तथा परा अनास अतिनासाश्च तिर्यज्ञास विनासिकाः गजसन्निभनासाश्च ललाटोच्चवसानिकाः हस्तिपादा महापादा गोपादा पादचूडिकाः अतिमात्र शिरोग्रीवो अतिमात्र कुचोदरीः अतिमात्रस्य नेत्राश्च दीर्घजिह्वानकास्तथा अजमुखीर्हस्तिमुखीर्गोमुखी सुखरिमुखीः हयाष्ट्रकरवक्त्राश्च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च क्रोधना कलहप्रियाः कराळा धूम्रकेशिश्च राक्षसीर्विकृताननाः पिबन्ति सततं पानं सदा मांससुराप्रियाः मांसशोणितदिग्धाङ्गी मांसशोणितभोजनाः ताददर्श कपिश्रेष्ठोर्रोमहर्षणदर्शनाः स्कन्दवन्तमुपासीनाः परिवार्य वनस्पतिम् तस्याधस्ताच्चातां देवीं राजपुत्रीमनिन्धताम् लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजां निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजां क्षीणपुण्यां च्युत्यातां भूमौ तारां निपतितामिव चारित्र्यव्यपदेशाढ्यां भर्तृदर्शनदुर्गुतां भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणां राक्षसादिपसंवृद्धां बन्धुभिश्च विनाकृतां वियुतां सिंहसंवृद्धां भद्दां गजवधूमिव चन्द्ररेखां पयोधान्ते शारदाभ्रैरिवावृतां क्लिष्टरूपमसंस्पर्शात् अयुक्तामिव वल्लिकीं सीतां भर्तृवशे युक्ताम् अयुक्तां राक्षसीवशे अशोकवनिका मध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं ददर्श हनुमान् देवीं लतां कुसुमितामिव सा मलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणाली पङ्कदिग्देवा विभाति न विभाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीं संवृता मृगसाभाक्षीं ददर्श हनुमान् कपिः तां देवीं दीनवदनाम् अदीनां भर्तृतेजसा रक्षितां स्वेन शीलेन सीतामसितलोचनां तां दृष्ट्वा हनुमान् सीतां मृगशाभनिवेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासै वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानां दुःखस्योर्मिमिवोत्थितां तां क्षमां सुविभुक्ताङ्गीं वीणाभरणशोभनीं प्रहर्षमतुलं लेभे मारुतिप्रेक्ष्य मैथिलीं हर्षजानि च सोऽश्रूणि तां दृष्ट्वा मदिरेक्षणां मुमोच हनूमांस्तत्र नमश्चक्रे च राघवम् नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शन संहृष्टो
हनुमान् संवृतोऽभवत्। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 17 सर्गः।